ज्ञानपरम्परायाः कश्चन विशिष्टः स्तम्भः वर्तते आयुर्वेदः। अतः आयुर्वेदशास्त्रे ये अत्यन्तं दक्षाः वर्तन्ते तादृशाः वर्तन्ते वैद्याः पाञ्चाभायिवी दमणिया महाभागाः, तेषां सहधर्मचारिणी श्रीमती दक्षाबेन महाभागाः अपि अस्माभिः अत्र अनुरुन्ध्यन्ते। कृपया भवती अपि अत्र आगत्य आसनम् अलङ्करोतु। एतेषां एतेषां वैद्य पाञ्चाभाई दमणिया महोदयानां कृते महानुभावैः संस्कृतश्रीः इति सम्माननं प्रदत्तं वर्तते। तेषां प्रशस्तिपत्रवाचनाय अहं साहित्यमर्मज्ञान् डॉक्टर जिगर महोदयान् अहं सादरम्